श्री भैरवी गायत्री ओम त्रिपुरायै च विद्महे भैरव्यै च धीमहि तन्नो देवी प्रचोदयात्। भैरवी मंत्रः स्रैं स्ट्रीम स्रैं स्रौः। श्री भैरवी स्तवराजः ब्रह्मादय स्तुतिशतैरपि सूक्ष्मरूपं जानन्ति नैव जगदादिमनादिमूर्तिं तस्माद्वयं कुचनतां नवकुङ्कुमाभां स्थूलां स्तुमः सकलवाङ्मयमातृभूतां। सद्यः समुद्यत सहस्रदिवाकराभां विद्याक्षसूत्रवरदाभयचिह्नहस्तां नेत्रोत्पले स्त्रिभिरलङ्कृतवक्त्रपद्मां त्वां तारहाररुचिरां त्रिपुरे भजामः। सिन्दूरपूररुचिरं कुचभारनम्रं जन्मान्तरेषु कृतपुण्यफलैकगम्यम् अन्योन्यभेदकलहाकुलमानसास्ते जानन्ति किं जडधियस्तव रूपमम्ब। स्थूलां वदन्ति मुनयः श्रुतयो गृणान्ति सूक्ष्मां वदन्ति वचसामधिवासमन्ये त्वां मूलमाहुरपरे जगतां भवानि मन्यामहे वयम् अपारकृपाम्बुराशिं। चन्द्रावतं सकलितां शरदिन्दुशुभ्रां पञ्चाशदक्षरमयीं हृदि भावयन्तीं त्वां पुस्तकं जपवटीममृताम्बुकुम्भं व्याख्यां च हस्तकमलैः दधतीं त्रिनेत्रां। शम्भुस्त्वमद्रितनया कलितार्धभागो विष्णुस्त्वमम्ब कमलापरिरब्धदेहः पद्मोद्भवस्त्वमपि वागधिवासभूमिः तेषां क्रियाश्च जगति त्रिपुरे त्वमेव। आश्रित्य वाग्भवमुदाश्चतुरः परादीन् भावान् पदेषु विहितान् समुदीरयन्तीं कण्ठादिभिश्च कर्णैः परदेवतां त्वां सञ्चिन्मयीं हृदि कदापि न विस्मरामि। आकुञ्च्य वायुमवचित्य च वैरिषट्कम् आलोक्य निश्चलधिया निजनासिकाग्रं ध्यायन्ति मूर्ध्नि कलितेन्दुकलावतंसं त्वद्रूपमम्ब कृतिनस्तरुणार्कमित्रं। त्वं प्राप्य मन्मतरिपोर्वपुरर्धभागं सृष्टिं करोषि जगताम् इति वेदवादः। सत्यं तदद्रितनये जगदेकमातः नो चेदशेषजगतः स्थितिरेव न स्यात्। पूजां विधाय कुसुमैः सुरपादपानां पीठे तवाम्ब कनकाचलगह्वरेषु गायन्ति सिद्धवनिताः सह किन्नरीभिः आस्वादिता सवरसारुणनेत्रपद्माः। विद्युद्विलासवपुषः श्रियमुद्वहन्तीं यान्तीं स्ववासभवनाच्छिवराजधानीं सौषुम्नवर्त्मकमलानि विकासयन्तीं देवीं भजे हृदि परामृतसिक्तगात्रां। आनन्दजन्मभवनं भवनं श्रुतीनां चैतन्यमात्रतनुम् अम्ब तवाश्रयामि। ब्रह्मेश विष्णुभिरुपासितपादपद्मां सौभाग्यजन्म वसति त्रिपुरे यथावत्। शब्दार्थभाविभवनं सृजतीन्दुरूपा
या तद्विभर्ति पुनरक्ततनुः स्वशक्त्या ब्रह्मात्मिका हरति तत्सकलं युगान्ते तां शारदां मनसि जातु न विस्मरामि नारायणीति नरकार्णवतारिणीति गौरीति खेदशमनीति सरस्वतीति ज्ञानप्रदेति नयनत्रयभूषितेति त्वामद्रिराजतनये बहुधा वदन्ति ये स्तुवन्ति जगन्मातः श्लोकैर्द्वादशभिः क्रमात् स्वामनुप्राप्य वाक्सिद्धिं प्राप्नुयुस्ते नराः श्रियम् इति रुद्रयामले भैरवीस्तोत्रं समा